अथाष्टाविंशः सर्गः। स तदा वालिनम् हत्वा सुग्रीवमभिषिच्य च वसन्माल्यवतः पृष्ठे रामो लक्ष्मणमब्रवीत् अयम् सकालः सम्प्राप्तः समयोऽद्य जलागमः सम्पश्यत्वम् नभो मेघैः संवृतम् गिरिसन्निभैः नवमासधृतम् गर्भम् भास्करस्य गभस्तिभिः पीत्वा रसम् समुद्राणाम् द्यौः प्रसूते रसायनम् शक्यमम्बरमारुह्य मेघसोपानपङ्क्तिभिः कुटजार्जुनमालाभिरलङ्कर्तुम् दिवाकरः सन्ध्यारागोत्थितैस्ताम्रैरन्तेष्वपि च पाण्डुभिः स्निग्धैरभ्रपटच्छेदैर्बद्धव्रणमिवाम्बरम् मन्दमारुतिनिश्वासम् सन्ध्याचन्दनरञ्जितम् आपाण्डुजलदम् भाति कामातुरमिवाम्बरम् एषा घर्मपरिक्लिष्टा नववारिपरिप्लुता सीतेव शोकसन्तप्ता महीबाष्पम् विमुञ्चति मेघोदरविनिर्मुक्ताः कर्पूरदलशीतलाः शक्यमञ्जलिभिः पातुम् वाताः केतकगन्धिनः एष फुल्लार्जुनः शैलः केतकैरभिवासितः सुग्रीव इव शान्तारिर्धाराभिरभिषिच्यते मेघकृष्णाजिनधराधारा यज्ञोपवीतिनः मारुतापूरितगुहाः प्राधीता इव पर्वताः कषाभिरिव हैमीभिर्विद्युद्भिरभिताडितम् अन्तस्तनितनिर्घोषम् सवेदनमिवाम्बरम् नीलमेघाश्रिता विद्युत्स्फुरन्ती प्रतिभाति मे स्फुरन्ती रावणस्याङ्के वैदेहीव तपस्विनी इमास्तामन्मथवताम् हिताः प्रतिहता दिशः अनुलिप्ता इव घनैर्नष्टग्रहनिशाकराः क्वचिद्बाष्पापि संवृद्धान् वर्षागमसमुत्सुकान् कुटजान् पश्य सौमित्रे पुष्पितान् गिरिसानुषु मम शोकाभिभूतस्य कामसन्दीपनान् स्थितान् रजः प्रशान्तम् सहिमोऽद्य वायुर्निदाघदोषप्रसराः प्रशान्ताः स्थिता हि यात्रा वसुधाधिपानाम् प्रवासिनो यान्ति नराः स्वदेशान् सम्प्रस्थिता मानसवासलुब्धाः प्रियान्विताः सम्प्रति चक्रवाकाः अभीक्ष्णवर्षोदकविक्षतेषु यानानि मार्गेषु न सम्पतन्ति क्वचित् प्रकाशम् क्वचिदप्रकाशम् नभः प्रकीर्णाम्बुधरम् विभाति क्वचित् पर्वतसन्निरुद्धम् रूपम् यथा शान्तमहार्णवस्य व्यामिश्रितम् सर्जकदम्बपुष्पैर्नवम् जलम् पर्वतधातुताम्रम् मयूरकेकाभिरनुप्रयातम् शैलापगाः शीघ्रतरम् वहन्ति रसाकुलम् षट्पदसन्निकाशम् प्रभुज्यते जम्बुफलम् प्रकामम् अनेकवर्णम् पवनावधूतम् भूमौ पतत्याम्रफलम् विपक्वम् विद्युत्पताकाः सबलाकमालाः शैलेन्द्रकूटाकृतिसन्निकाशाः गर्जन्ति मेघाः समुदीर्णनादा मत्ता गजेन्द्रा इव संयुगस्थाः वर्षोदकाप्यायितशाद्वलानि प्रवृत्तनृत्तोत्सवबर्हिणानि वनानि निर्वृष्टबलाहकानि पश्यापराह्नेष्वधिकम् विभान्ति समुद्वहन्तः सलिलातिभारम् बलाकिनो वारिधरा नदन्तः महत्सु शृङ्गेषु महीधराणाम् विश्रम्य पुनः प्रयान्ति मेघाभिकामा परिसम्पतन्ती सम्मोदिता भाति बलाकपङ्क्तिः वातावधूता वरपौण्डरीकीलम्बेव मालारुचिराम्बरस्य बालेन्द्रगोपान्तरचित्रितेन विभाति भूमिर्नवशाद्वलेन गात्रानुपृक्तेन शुकप्रभेण नारीवलाक्षोक्षितकम्बलेन निद्राशनैः केशवमभ्युपैति द्रुतम् नदीसागरमभ्युपैति हृष्टा बलाका घनमभ्युपैति कान्ता सकामा प्रियमभ्युपैति जाता वनान्ताः शिखिसु प्रनृत्ता जाताः कदम्बाः स कदम्बशाखाः जाता वृषागोषु समानकामा जाता महीसस्य वनाभिरामा
वहन्ति वर्षन्ति नदन्ति भान्ति ध्यायन्ति नृत्यन्ति समाश्वसन्ति नद्यो घनामत्तगजावनाम् ताः प्रिया विहीनाः शिखिनः प्लवङ्गमाः प्रहर्षिताः केतकि पुष्पगन्धमाघ्रायमत्तावननिर्झरेषु प्रपातशब्दाकुलिता गजेन्द्राः सार्धम् मयूरैः समदा नदन्ति धारानिपातैरभिहन्यमानाः कदम्बशाखासु विलम्बमानाः क्षणार्जितम् पुष्परसावगाढम् शनैर्मदम् षट्चरणास्त्यजन्ति अङ्गारचूर्णोत्करसन्निकाशैः फलैः सुपर्याप्तरसैः समृद्धैः जम्बूद्रुमाणाम् प्रविभान्ति शाखानि पीयमाना इव षट्पदौघैः तडित्पताकाभिरलङ्कृतानामुदीर्णगम्भीरमहारवाणाम् विभान्ति रूपाणि बलाहकानाम् रणोत्सुकानामिव वारणानाम् मार्गानुगः शैलवनानुसारी सम्प्रस्थितो मेघरवम् निशम्य युद्धाभिकामः प्रतिनादशङ्की मत्तो गजेन्द्रः प्रतिसन्निवृत्तः क्वचित् प्रगीता इव षट्पदौघैः क्वचित् प्रनृत्ता इव नीलकण्ठैः क्वचित् प्रमत्ता इव वारणेन्द्रैर्विभान्त्यनेकाश्रयिणो वनान्ताः कदम्बसर्जार्जुनकन्दलाढ्या वनान्तभूमिर्मधुवारिपूर्णा मयूरमत्ताभिरुतप्रनृत्तैरापानभूमिप्रतिमा विभाति मुक्ता समाभम् सलिलम् पतद्वै सुनिर्मलम् पत्रपुटेषु लग्नम् हृष्टा विवर्णच्छदना विहङ्गाः सुरेन्द्रदत्तम् तृषिताः पिबन्ति षट्पादतन्त्री मधुराभिधानम् प्लवङ्गमोदीरितकण्ठतालम् आविष्कृतम् मेघमृदङ्गनादैर्वनेषु सङ्गीतमिव प्रवृत्तम् क्वचित् प्रनृत्तैः क्वचिदुन्नदद्भिः क्वचिच्च वृक्षाग्रनिषण्णकायैः व्यालम्बबर्हाभरणैर्मयूरैर्वनेषु सङ्गीतमिव प्रवृत्तम् स्वनैर्घनानाम् प्लवगाः प्रबुद्धा विहाय निद्राम् चिरसन्निरुद्धा अनेकरूपाकृतिवर्णनादा नवाम्बुधाराभिहता नदन्ति नद्यः समुद्वाहितचक्रवाकास्तटानि शीर्णान्यपवाहयित्वा दृप्ता नवप्रावृतपूर्णभोगा धृतम् स्वभर्तारमुपोपयान्ति नीलेषु नीला नववारिपूर्णा मेघेषु मेघाः प्रतिभान्ति सक्ताः दवाग्निदग्धेषु दवाग्निदग्धाः शैलेषु शैला इव बद्धमूलाः प्रमत्तसन्नादितबर्हिणानि सशक्रगोपाकुलशाद्वलानि चरन्ति नीपार्जुनवासितानि गजाः सुरम्याणि वनान्तराणि नवाम्बुधाराहतकेसराणि द्रुतम् परित्यज्य सरोरुहाणि कदम्बपुष्पाणि सकेसराणि नवानि हृष्टा भ्रमराः पिबन्ति मत्ता गजेन्द्रा मुदिता गवेन्द्रा वनेषु विक्रान्ततरा मृगेन्द्राः रम्या नगेन्द्रा निभृता नरेन्द्राः प्रक्रीडितो वारिधरैः सुरेन्द्रः मेघाः समुद्भूतसमुद्रनादा महाजलौघैर्गगनावलम्बाः नदीस्तटाकानि सरांसि वापीर्महीम् च कृत्स्नामपवाहयन्ति वर्षप्रवेगा विपुलाः पतन्ति प्रभान्ति वाताः समुदीर्णवेगाः प्रणष्टकूलाः प्रवहन्ति शीघ्रम् नद्यो जलम् विप्रतिपन्नमार्गाः नरैर्नरेन्द्रा इव पर्वतेन्द्राः सुरेन्द्रदत्तैः पवनोपनीतैः घनाम्बुकुम्भैरभिषिच्यमाना रूपम् श्रियम् स्वामिव दर्शयन्ति घनोपगूढम् गगनम् न तारा न भास्करो दर्शनमभ्युपैति नवैर्जलौघैर्धरणी वितृप्ता तमो विलिप्ता न दिशः प्रकाशाः महान्ति कूटानि महीधराणाम् धाराविधौतान्यधिकम् विभान्ति महाप्रमाणैर्विपुलैः प्रपातैर्मुक्ताकलापैरिव लम्बमानैः शैलोपलप्रस्खलमानवेगाः शैलोत्तमानाम् विपुलाः प्रपाताः गुहासु सन्नादितबर्हिणासु हारा विकीर्यन्त इवावभान्ति
शीघ्रप्रवेगा विपुलाः प्रपाता निर्धौतशृङ्गोपतला गिरीणाम् मुक्ताकलापप्रतिमाः पतन्तो महागुहोत्सङ्गतलैर्ध्रियन्ते सुरतामर्दविच्छिन्नाः स्वर्गस्त्रीहारमौक्तिकाः पतन्ति चातुरादिक्षुतो यधाराः समन्ततः विलीयमानैर्विहगैर्निमीलद्भिश्च पङ्कजैः विकसन्त्या च मालत्या गतोस्तम् ज्ञायते रविः वृत्ता यात्रा नरेन्द्राणाम् सेनापथ्येव वर्तते वैराणि चैव मार्गाश्च सलिलेन समीकृताः मासि प्रौष्ठपदे ब्रह्म ब्राह्मणानाम् विवक्षता अयमध्याय समयः सामगानामुपस्थितः विवृत्तकर्मायतनो नूनम् सञ्चितसञ्चयः आषाढीमभ्युपगतो भरतः कोसलाधिपः नूनमापूर्यमाणायाः सरैवावर्धते रयः माम् समीक्ष्य समायान्तमयोध्याया इव स्वनः इमा स्फीतगुणावर्षाः सुग्रीवः सुखमश्नुते विजितारिः सदारश्च राज्ये महति च स्थितः अहम् तु हृतदारश्च राज्याच्च महतश्च्युतः नदीकूलमिव क्लिन्नमवसीदामि लक्ष्मणा शोकश्च मम विस्तीर्णो वर्षाश्च भृशदुर्गमाः रावणश्च महान् शत्रुरपारः प्रतिभाति मे अयात्राम् चैव दृष्ट्वेमाम् मार्गांश्च भृशदुर्गमान् प्रणते चैव सुग्रीवेन मया किञ्चिदीरितम् अपि चापि परिक्लिष्टम् चिराद्दारैः समागतम् आत्मकार्यगरीयस्त्वाद्वक्तुम् नेच्छामि वानरम् स्वयमेव हि विश्रम्य ज्ञात्वा कालमुपागतम् उपकारम् च सुग्रीवो वेत्स्यते नात्र संशयः तस्मात् कालप्रतीक्षोऽहम् स्थितोऽस्मि शुभलक्षणा सुग्रीवस्य नदीनाम् च प्रसादमभिकाङ्क्षयन् उपकारेण वीरो हि प्रतीकारेण युज्यते अकृतज्ञो प्रतिकृतो हन्ति सत्त्ववताम् मनः अथैव मुक्तः प्रणिधाय लक्ष्मणः कृताञ्जलिस्तत्प्रतिपूज्य भाषितम् उवाच रामम् स्वभिरामदर्शनम् प्रदर्शयन् दर्शनमात्मनः शुभम् यदुक्तमेतत्तव सर्वमीप्सितम् नरेन्द्रकर्ता न चिराद्धरीश्वरः शरत्प्रतीक्षः क्षमतामिदम् भवान् जलप्रपातम् रिपुनिग्रहे धृतः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 28 सर्गः।